श्रीमहालक्ष्मी अष्टोत्तरशतनामस्तोत्रं ध्यानम् वन्दे पद्मकरां प्रसन्नवदनां सौभाग्यदां भाग्यदां हस्ताभ्याम् अभयप्रदां मणिगणैर्नानाविधैर्भूषितां भक्ताभीष्टफलप्रदां हरिहरब्रह्मादिभिर्सेविताम् पार्श्वे पङ्कजशङ्खपद्मनिधिभि युक्तां सदां शक्तिभि सरसिजनयने सरोजहस्ते धवलतरां सुखकन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे प्रसीद मह्यम् ॐ प्रकृतिं विकृदिं विद्यां सर्वभूतहिदप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकाम् वाचं पद्मालयां पद्मां शुचिं स्वाहां स्वतां सुधां धन्यां हिरण्मयीं लक्ष्मीं नित्यपुष्टां वि अदितिं च दिदीं दीप्तां वसुधां वसुतारिणीं नमामि कमलां कान्तां काम्यां क्षीरोदसम्भवाम् अनुग्रहप्रदां बुद्धिं अनघां हरिवल्लभां अशोकां अमृदां दीतां लोकशोगविनाशिनी नमामि धर्मनिलयां करुणां लोकमादरं पद्मप्रियां पद्महस्तां पद्माक्षीं पद्मसुन्दरीं पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमां पद्ममालाधरां देवीं पद्मिनीं पद्मगन्धिनीं पुण्यगन्धां सुप्रसन्नां प्रसादाभिमुखीं प्रभां नमामि चन्द्रवदनां चन्द्रां चन्द्रसहोदरीं चतुर्भुजां चन्द्ररूपां इन्दिरां इन्दुशीतलां आह्लादजननीं पुष्टिं शिवां शिवकरीं सदीं विमलां विश्वजननीं तुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करिणीं शान्दां शुक्लमाल्याम्बरां श्रियं भास्करीं बिल्वनिलयां परारोहां यशस्विनीं वसुन्दरां मुदाराङ्गां हरिणीं हेममालिनीं धनधान्यकरीं सिद्धिं स्त्रैणसौम्यां शुभप्रदां नृपवेश्मगदां नन्दां वरलक्ष्मीं वसुप्रदां शुभां हिरण्यप्राकारां समुद्रतनयां जयां नमामि मङ्गलां देवीं विष्णुवक्षस्थलस्थिताम् विष्णुपत्नीं प्रसन्नाक्षीं नारायणसमाश्रितां दारिद्र्यध्वंसिनीं देवीं सर्व उपद्रववारिणीं नमदुर्गां महाकालीं ब्रह्मविष्णुशिवात्मिकां त्रिकालज्ञानसम्पन्नां नमामि भुवनेश्वरीं लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गतामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्गुरां श्रीमन्मदकडाक्षलब्धविभवद् ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियाम् मादर्नमामि, कमले कमलाय दाची श्रीविष्णुहृद्कमलवासिनि विश्वमादा क्षीरोदजे कमलकोमलगर्भगौरी लक्ष्मीप्रसीदसदं नमतां शरण्ये त्रिकालं यो जभेद् षण्मासं विजितेन्द्रिया दारिद्र्यध्वंसनं कृत्वा सर्वमाप्नोति यत्नदा देवी नाम सहस्रेषु पुण्यम् अष्टोत्तरं शतं येन श्रियमवाप्नोति कोटिजन्म भृगुवारे शतं धीमान् पडेत् वल्सरमात्रगम् अष्टैश्वर्यमवाप्नोति कुबेर इव भूदले दारिद्र्यमोचनं नाम स्तोत्र अम्बाबरं शतम् येन श्रियमवाप्नोति कोडिजन्म दरिद्रता भुक्त्वा तु विपुलान् भोगान् अस्य सायुजमाप्नुयात् प्रातःकाले पठे नित्यं सर्वदुःखोपशान्दये पठंस्तु चिन्तये देवीं सर्वाभरणभूषिदां पठंस्तु चिन्तये देवीं सर्वाभरणभूषिताम् इति श्रीलक्ष्मी अष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्